ॐ ग्लौं गं गणपतये नमः श्रीगुरुभ्यो नमः श्रीगणपतिमन्त्राक्षरावळिस्तोत्रं श्रीदेव्य उवाच विना तपो विना ध्यानं विना होमं विना जपम् अनायासेन विघ्ने स प्रीणनं वद मे प्रभो महेश्वर उवाच मन्त्राक्षरावलिस्तोत्रं महासौभाग्यवर्धनम् दुर्लभं दुष्टमनसां सुलभं शुद्धचेतसां महागणपतिप्रीतिप्रतिपादकमञ्जसा कथयामि घनश्रोणीकर्णाभ्यामवतंसया ओङ्कारवलयाकारम् अच्छकल्लोलमालिकम् ऐक्षवं चेतसा वन्दे सिन्धुं सन्धुक्षितस्वनं श्रीमन्तमिक्षु जलदे अन्तरभ्युदितं नुमः मणिद्वीपं महाकारं महाकल्पं महोदयं ह्रीप्रदेन महाधाम्ना धाम्नामीशे विभाकरे कल्पोद्यानस्थितं वन्दे भास्वन्तं मणिमण्डपम् क्लीबस्यापि स्मरोन्मादकारिशृङ्गारशालिनी तन्मध्ये गणनाथस्य मणिसिंहासनं भजे ग्लौकलाभिरिवाच्छाभिस्त्रीव्रादिनवशक्तिभिः जुष्टं लिपिमयं पद्मं धर्माद्याश्रयमाश्रये गम्भीरमिव तत्राप्तिं वसन्तं त्र्यश्रमण्डले उत्सङ्गगतलक्ष्मीकम् उद्यत्तिग् मांशुपाटलम् गदेक्षु कार्मुकरुजाचक्राम्बुजगुणोत्पलै व्रीह्यग्रनिजदन्ताग्रकलसीमातुलुङ्गकै नशस्तवर्णवाच्यस्य दारिद्र्यस्य विभञ्जकै एतैरेकादशकरान् अलङ्कुर्वाणमुन्मदम् परानन्दमयम् भक्तप्रत्यूहव्यूहनासनम् परमार्धप्रबोदाब्धिं पश्यामि गणनायकं तत्पुरः प्रस्फुरद्बिल्व मूलपीठसमाश्रयौ रमा रमेशौ विमृसाम्यशेषसुभदायकौ येन साकल्पं सायुधं वन्दे तं साम्बं परमेश्वरम् वरसम्भोगरुचिरौ पश्चिमे पिप्पलाश्रयौ रमणीयतरौ वन्दे रतिपुष्पशिलीमुखौ रममाणौ दिक्फलिनीतले भूभूधरावुदाराभौ भजे भुवनपालकौ वलमानवपुर्योतिः कडारितकककुप्तटी हृदयाद्यङ्गषड् देवी रङ्गरक्षाकृते भजे रथकाण्डरुचिर्चोत्स्ना काशगण्डस्रवन्मदं बुद्ध्याश्लेषकृतामोदमामोदं देवमाश्रये दलत्कपोलविगलन्मधारावलाहकं समृद्धि प्रमोदं हृदि भावये परिरब्धतनुं भजे भुजप्रकाण्डसच्चायं सुमुखं कल्पपादपं वन्दे तुन्दिलमिन्धानं चन्द्रकन्दलसीतलं दुर्मुखं मदनावत्या निर्मितालिङ्गनामृतं जम्भवैरिकृताभृच्यौ जगदभ्युदयप्रदौ अहं मदत्र वा विघ्नौ हतयेत्वेन संश्रये नवश्रृङ्गाररुचिरौ नमत्सर्वसुरासुरौ द्राविणी विघ्नकर्तारौ द्रावयेतां दरिद्रतां मेदुरं मौक्तिकासारं वर्षन्तौ भक्तिशालिनां वसुधाराशङ्खनिधि वाक्पुष्पाञ्जलिभिस्तुमः स्तुमहा वर्षन्तौ रत्नवर्षेण वलत्पालातपद्विशौ वरदौ नमतां वन्दे वसुधा पद्मसेवधि समिताधिमहाव्याधि सान्द्रानन्दकरं दिता ब्रह्मादि कलये शक्ति शक्तीनामभिवृद्धये मामवं तु महेन्द्रात्या दिक्पाला दर्पशालिनः श्रीगणाधीशम् सवाहायुधशक्तयः नवीनपल्लवच्छाया दायादवपुरुज्ज्वलं यजमानतनुं यागरूपिणं यज्ञपूरुषं यमं यमवतामर्च्यं यत्नभाजामदुर्लभं स्वारस्वपरमानन्दस्वरूपं स्वयमुद्गतम् स्वयं वेद्यं स्वयं शक्तं स्वयं कृत्यत्रयाकरं त्रयाकरं हारकेयूरमकुटकनकाङ्गदकुण्डलै अलङ्कृतं च विघ्नानां हर्तारं देवमाश्रये मन्त्राक्षरावलिस्तोत्रं कथितं तव सुन्दरी समस्तमीप्सितं तेना सम्पादय शिवे शिवम् इति శ్రీ గణపతి మంత్రాక్షరావళి స్తోత్రం ఇప్పటివరకు ఈ వీడియో విన్నందుకు ధన్యవాదాలు ఇలాంటి వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి బెల్ బటన్ని యాక్టివేట్ చేసుకోండి